ఓం గ్లౌం గం గణపతయే నమః. శ్రీ గురుభ్యో నమః. అందరికీ నమస్కారం. శ్రీ రుణహర్తృ గణేశ స్తోత్రం. సృష్ట్యాదౌ బ్రహ్మణా సమ్యక్ పూజితః ఫలసిద్ధయే సదైవ పార్వతీపుత్రః రుణనాశం కరోతు మే. త్రిపురస్య వధాత్ పూర్వం శంభునా సమ్యగర్చితః సదైవ పార్వతీపుత్రః ऋणनाशं करोतु मे. हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे. महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे. तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे. भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे. शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे. पालनाय स्वतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे. इदं ऋणहरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः. दारिद्र्यार्तारुणान्मुक्तः कुबेरसम्पदं व्रजेत्. फणं तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः. ॐ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट्. इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः. एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्. बृहस्पतिसमोज्ञाने धने धनपतिर्भवेत्. अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यग् वाञ्छितं फलमाप्नुयात्. भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः. अधः प्रयोगः. अस्य श्रीऋणहर्तृगणपतिस्तोत्रमहामन्त्रस्य सदाशिवऋषिः अनुष्टुप्छन्दः. श्रीऋणहर्तृगणपतिर्देवता ग्लौं बीजं गः शक्तिः गं कीलकं मम सकलऋणनाशने जपे विनियोगः. करन्यासः. ॐ गणेश अङ्गुष्ठाभ्यां नमः. ॐ ऋणं छिन्दितर्जनीभ्यां नमः. ॐ वरेण्यं मध्यमाभ्यां नमः. ॐ हुं अनामिकाभ्यां नमः. ॐ नमः कनिष्ठिकाभ्यां नमः. ॐ फट् करतलकरपृष्ठाभ्यां नमः. षडङ्गन्यासः. ॐ गणेशहृदयाय नमः. ॐ ऋणं छिन्दि शिरसे स्वाहा. ॐ वरेण्यं शिखायै वषट्. ॐ हुं कवचाय हुं. ॐ नमः नेत्रत्रयाय वौषट्. ॐ फट् अस्त्राय फट्. ध्यानं सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं. सिद्धैर्युतं तं प्रणमामि देवं. लमित्यादिपञ्चपूजा मन्त्रः. ॐ गणेशऋणं छिन्दिवरेण्यं हुं नमः फट् इति श्रीकृष्णयामलतन्त्रे उमामहेश्वरसंवादे श्री ऋणहर्तృగణేశస్తోత్రం. ఇప్పటివరకు ఈ వీడియో విన్నందుకు ధన్యవాదాలు. ఇలాంటి వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, బెల్ బటన్ని యాక్టివేట్ చేసుకోండి.